श्रीमन्नारायणीयं पतिहेडवदशकं ध्रुवचरितम् उत्तानपादनुपतेर्मनुनन्दनस्य जाया बभूव सुरुचिर्नितरामभीष्ट अन्या सुनीतिरिति भर्तुरनादृतासा त्वामेव नित्यमगतिः शरणं गता भूत् अङ्केऽपितुः सुरुचिपुत्रकमुत्तमं तं दृष्ट्वा ध्रुवः किल सुनीतिसुतोधिरोक्ष्यन् आचिक्षिपे किल शिशुः सुतारां सुरुच्या खलु भवद्विमुखैरसूया त्वन्मोहिते पितरि पश्यति दाववश्ये दूरं दुरुक्तिनिहतः स गतो निजाम्बां सापि स्वकर्मगति सन्तरणाय पुंसां त्वत्पादमेव शरणं शिशवे आकर्ण्यसोऽपि भवदर्चननिश्चितात्मा मानी निरेत्य नगरात् किल पञ्चवर्षः सन्दृष्टनारदनिवेदितमन्त्रमार्गः त्वामारराधतपसा मधुकाननान्ते ताते हृदये नगरीं गतेन श्रीनारदेन परिसान्त्वितचित्तवृत्तौ बाला स्वदर्पितमनाः क्रमवर्धितेन निन्ये खटोरतपसा किल पञ्चमासान् तावत्तपोबलनिरुच्छ्वसिते दिगन्ते देवार्तितस्वमुदयत्करुणाद्रचेताहं त्वद्रूपचिद्रसनिलीनमतेः पुरस्तात् आविर्बभूविथ गरुडाधिरूढः दर्शनप्रमदभारतरङ्गितं तं दृग्भ्यां निमग्नमिव रूपरसायनेते तुष्णुषमाणमवगम्य कपोलदेशे संसृष्टवानसिद्धरेण तथादरेण तावद् प्रणुवन्तमेनम् आभाशथा स्वमवगम्य तदीयभावं राज्यं चिरं समनुभूय भूयः सर्वोत्तरं ध्रुवपदं विनिवृत्तिहीनम् इत्युचुषित्वयि गतेर्नुपनन्दनोऽसौ आनन्दिता किल जनो नगरीमुपेतः रे चिरम्भवदनुग्रहपूर्णकामः ताते गते च वनमादृतराज्यभारः यक्षेण देवनिहते पुनरुत्तमेऽस्मिन् यक्षैः स युद्धनिरतो विरतो मनुक्त्या शान्त्या प्रसन्नहृदयात् धनदादुपेतात् त्वद्भक्तिमेव सुदृढामवृणोन्महात्मा अन्ते भवत्पुरुषनीतविमानयातो मात्रा समं ध्रुवपदे मुदितोयमास्ते एवं स्वभृत्यजनपालनलोलधीस्त्वं वातालयाधिपनिरुन्धिमयौघान् मा ध्रुवचरितमु अनु दशकं समाप्तम् ॐ नमो भगवते वासुदेवाय ॐ नमो भगवते वासुदेवाय ॐ नमो भगवते वासुदेवाय नारायण नारायण गोविन्द श्रीमन्नारायण नारायण गोविन्द नारायण नारायण गोविन्द लक्ष्मीनारायण नारायण गोविन्द